गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरुर्मूर्ते भोजामूलं गुरुकृपः गुरवे सर्वलोकानां निषधे पवयोधिनां निषधे सर्वम् अश्वदाचार्यपर्यन्तं वन्दे गुरुपरम्परं येयादहिरिपीठस्थं सद्गुणस्तोमभोजनं गुरुनाथं वितेन्द्रिणां वन्दे इन्द्रियनिग्रहं परमेष्टिता गुरुभ्यो नमः। परात्परगुरुभ्यो नमः। श्रीकालास्तेन्द्रमहास्वामिने नमः। सर्वेभ्यो महागुरुभ्यो भ्यो महागुरुभ्यो नमः। अखण्डमण्डलाकारं व्याप्तं तेन चराचरं तत्परं दर्शनं योगं तस्मै श्रीगुरवे नमः। नमः। अखण्डमण्डलाकारं व्याप्तं तेन चराचरं तत्परं दर्शनं योगं तस्मै श्रीगुरवे नमः। हरिः ओं देवीं भारतदेवास्थाने विश्वभावामन्त्रस्नानमन्त्रेषमोषन्तवाहनां धेनुर्भागस्मां प्रपदस्थितैतुः अयं मुहूर्तस्तमुहूर्तमस्तु एतत्सुवर्तकाले सूर्याधिरामानां ग्रहाणां येरे ग्रहाच्चन्दनगोल्यदा पदसिद्धिरस्तु अच्चन्दनगोल्यदा అనేక పూజా కార్యక్రమానికి సర్వ విగ్రహాలు అనుభవించాలని స్వామివారికి నమస్కరించుకోండి. ये ग्रहचंदनगोल्यदा बलसिद्धिरस्तु आदिशक्ति दुर्देवसंमजयं लोकर्तार विश्वकर्माणं सानकाध्यावहर्तया पंचवेद प्रत्यारकारकां गुणभेदं वाज्यसत्सरो भुण्डगमनतं गारणं ब्रह्म मुहूर्ते प्रणवञ्चम्राणि धामृण्यवासं रक्तसंदमनवाणः शुद्धसत्तं वदामहे यदो सम्पदविद्यां बुद्धिं च विद्यां प्रतिभां च रायुः तेषां विद्येवृतिस्यावोरस्तोजनार्तनः आपदापदाधारं दातारं सर्वसम्पदः लोकाभिरामं श्रीरामं भोजो भवभ्यो नमः। सर्वेभ्यो महाजनेभ्यो नमो नमः। आशक्तेन ब्रह्मस्वरूपाभ्यां उमामेश्वराभ्यां नमः। कांडे मेरोर दक्षिणभागे श्रीशैलश्चवाय्य प्रदेशे कृष्णा गोदावर्योर् मध्य प्रदेशे हरिहरसन्निधौ अस्मिन् वर्तमानभिवारे गदान्द्रभाणेनां नाम संवत्सरे आयने मासोत्तरमासे चौथ्यां वासरामासरः एकतां शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुणविजय विस्तारां तो श्रीमान् शिवदगोत्रोद्भवस्य అందరికీ ఈ యొక్క గోత్రనామాలు మనసులో అనుకోండి. మన గ్రామ గోత్రోద్భవ శాంతికి అన్ని గోత్రాలు ఉన్నాయి వీళ్ళందరూ సభాంధవానా సహకుటుంబానా మమ కుటుంబ క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మ అర్థ కామ్య మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం భక్తి జ్ఞాన వైరాగ్య సకలారిష్ట सकल दोष परिहारार्थं श्री गणाधिपति आंजनेय संपूर्ण अनुग्रह योग्यता फलसिद्ध्यर्थं मनोवांछा फलसिद्ध्यर्थं इष्टकाम्यार्थ फलसिद्ध्यर्थं पवित्रेण उत्वेन वर्तदेया भवायं सर्वं विश्वा भूतान्यावः प्राणापं प्रथमापो विराडापो साम्राडापो जन्ना उच्चापो सत्वापो ज्योतिरसोमृधो ब्रह्मभोर्भवस्वरापहं अगेय भैरवाक्षना गोदावरीयोर्नपहेसन्दगावे रेदरस्मिन् तन्दतोगो आयान्त देवो पूजाख्यं कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष्य पूजा द्रव्याणि सम्प्रोक्ष्य देवमात्मानं च सम्प्रोक्ष्य ततस्थिरसे धारयतां महाकलशोदकेन देवतानमावाहयामि स्थापयामि पूजयामि ओम अदने देवं चक्षुः वडरत्राणि हेमनं भोगां वपस्सेन दूरमुत्तरं देवं देवडयाय स्वस्तिः
स्थिरो भवावर्धोद्भवस्तपको भवातु प्रसन्नोद्धवस्थिरासनं गुरो श्रीमन्महागणाधिपदेवताभ्यो नमो नमः जाजाभेदानं तर्पयामि आवाहयामि तर्पयामि आदिवर्भाज्यं तर्पयामि तदगतकसिंहासनं समर्पयामि ओमेभ्यो वेदम्बरमित्रप्रजापतिस्सहनं प्रस्तावायशोभ्यं परमञ्जतु ब्रह्मेभ्यो वेदम्बरमस्तदेयः सुवर्णदिव्यजघ्यो वेदान्तारयामि ओमपि वस्त्रास्नादेनोऽपि चन्द्रयज्ञावृतण्यो ऋतो देवतोमः वस्त्रं समर्पयामि वस्त्रानन्तरं विघ्यो वेदं समर्पयामि ऐद्राचूर्णं ऐद्रजमयानीतं देवे कल्याणदायिनीं सौभाग्यहृतमिक्तं गृहे निर्वेद्राचूर्णं समर्पयामि कुङ्कुमं चौलं दिव्यं सर्वदामग्रप्रथमयानीतं देवं तत्प्रायुद्धं धास्याजां भवकुमारं तर्पयामि गन्धधारां रामृतवस्येकरे देवीश्वरे कुन्दर्वभूतानित्वामि होपक्मये श्रियं श्रीगन्धपादहो गन्धानि परिकुर्वयामि अक्षतप्राचित हेमेदा स्वच्छतादन्तपुस्तकावलपूर्णाक्षादोक्तपादोक्तानि तर्पयामि आय देवनाय देवदुर्वारोहन्तु विष्णुपुण्डरीकाणि समुद्रस्य गृहाणि मे श्रीमन्महागणाधिपदेवताभ्यो नमो नमः पुष्पाणि समर्पयामि श्वेतरुणाविद्याधा पञ्चवक्त्राणि रामया जोडयतान्नामानि हि पडकेशुन्यादभिविद्यारम्भा विवारेता प्रवेशज्योमेतः संध्यामिदं गणित्येवा विघ्नस्तनायायदेहे श्रीमन्महागणाधिपदेवताभ्यो नमो नमः शुभगाय नमः जगद्रक्षाय नमः विराट्रूपाय नमः जगन्मयाय नमः ज्योतिर्मयाय नमः गणाध्यक्षाय नमः बालचन्द्राय नमः जगद्गुरवे नमः प्रपञ्चकारिकाध्यक्षाय नमः सूर्यचन्द्राभ्योदनाय नमः श्वेतवर्णाय नमः विघ्नराजाय नमः पञ्चवक्त्राणवाणि रामयाय नमः सर्वविष्णुदायकाय नमः सर्वकार्यकपूजिताय नमः श्रीबुद्धेदत्तिसमेत श्रीमन्महागणाधिपदेवताभ्यो नमो नमः धूपमाग्रापयामि